श्री गुरुभ्यो नमः। हरि ओम। सहनावतु सहनौ भुनक्तु सहवीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। आप्यायन्तु ममाङ्गानि वाक् प्राणचक्षुश्रोत्रमधुबलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्यात् मामा ब्रह्म निराकरोत् अनिराकरणमस्तु अनिराकरणमेस्तु। तदात्मनि निरतेय उपनिषस्तु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। भद्रं कर्णे विसृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवजिदं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवः स्वस्ति न पूषा विश्ववेद स्वस्ति नस्तार्क्ष्यो अरिष्टनिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्ति। हरिः ॐ। तच्चय्योरावृणीमहे गातुं दज्ञाय गातुं यज्ञपदये दैवी स्वस्तिरस्तु स्वस्तिर्मानुषेभ्य ऊर्ध्वं जिगातु भेषजं सन्नो अस्तु त्रिपते सच्चतुष्पते। ॐ शान्ति शान्ति शान्ति। हरिः ॐ। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शांति शांति शांति। ओम तेजोसी तेजो मयि देहि वीर्यमसि वीर्यं मयि देहि बलमसि बलं मयि देहि ओजोसि ओजो मयि देहि मन्युरसि मन्युं मयि देहि साहोसि साहो मयि देहि। ॐ मधुवादारिदायते मधुक्षरति सिन्धवः माध्वेन सन्तोषदे मधुनक्तमुदोषसि मधुमत्पातिवकव्रजः मधुद्योरस्तु न पिता मधुमानो वनस्पते मधुमाहम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शांति। हरि ओम। तत्सत् श्री राम।